गुरुध्यानम् नित्याय सत्याय चिदात्मकाय नव्याय भव्याय परात्पराय शुद्धाय बुद्धाय निरंजनाय नमोस्तु नित्यं गुरुशेखराय श्रीनिवास ध्यानम् नंदनंदनमानंदम् इंद्रनीलम् निरंजनम् श्रीयशोदायशोदञ्च श्रीनिवासं भजे निशम् लक्ष्मीध्यानम् कल्याणिकमलेकान्ते कल्याणपुराणायिके कारुण्यकल्पलतिके पद्मावति नमोस्तुते अथ संकल्पः श्रीमदादिवराहक्षेत्रे विराजमानस्य देवदेवात्मकस्य जगद्रक्षणार्थं अवतीर्णस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीवेङ्कटेश्वरस्वामिनः अनुग्रहप्रसादेन सर्वेषां भक्तजनानां आधिव्याधि निवृत्तिद्वारा आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं विशूचिका कृमिजनित समस्त दुष्प्रभाव निवारणार्थं सर्वारिष्ट निवृत्तिद्वारा सकल श्रेयः अभिवृद्ध्यर्थं राजद्वारे राजमुखे सर्वदा दिग्विजय सिद्ध्यर्थं अस्मिन् देशे शीघ्रमेव वापीकूप कदाकादी परिपूरक सुवृष्टिप्राप्तिद्वारा सर्वसस्य अभिवृद्ध्यर्थं गोधन अभिवृद्ध्यर्थं समस्त पापक्षयार्थं च श्रीमन्महाभारत अन्तर्गते विराटपर्वणि यथाशक्ति षष्टितमाध्याय अन्तर्गत श्लोकपारायणम् श्री अश्विनी देवता स्तोत्र पारायणं च आचार्य मुखेन करिष्यामहे श्रीकृष्णध्यानम् गोपिकानां कुचद्वन्द्व कुङ्कुमाङ्कितवक्षसम् श्रीनिकेतं महेश्वासम् कृष्णं वन्दे जगद्गुरुम् देवी ध्यानम् या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता
नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः व्यासध्यानम् भारतस्य विधाता च भारतस्य विधाता च द्वितीय इव यो हरिः द्वितीय इव यो हरिः हरिभक्तिपरोयश्च हरिभक्तिपरोयश्च तस्मै श्रीगुरवे नमः तस्मै श्रीगुरवे नमः वैशंपायन उवाच वैशंपायन उवाच इति कर्णम् बीभत्सुः बीभत्सुः अपराजितः अपराजितः अभ्ययात् अभ्ययात् विसृजन् बाणान् विसृजन् बाणान् कायावरणभेदिनः कायावरणभेदिनः प्रतिजग्राह प्रतिजग्राह तं कर्णः तं कर्णः प्रियमाणो प्रियमाणो महारथः महारथः महता महता शरवर्षेण शरवर्षेण वर्षमाणमिव वर्षमाणमिव अम्बुदम् अम्बुदम् उत्पेतुः उत्पेतुः शरजालानि शरजालानि घोररूपाणि घोररूपाणि सर्वशः सर्वशः अविद्यत् अविद्यत् अश्वान् अश्वान् बाह्वोश्च बाह्वोश्च हस्तावापम् हस्तावापम् पृथक् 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 सोमृष्यमाणः सोमृष्यमाणः कर्णस्य कर्णस्य निषङ्गस्य निषङ्गस्य अवलम्बनम् अवलम्बनम् चिच्छेद चिच्छेद निशिताग्रेण निशिताग्रेण शरेण शरेण नतपर्वण नतपर्वण उपासंगात उपासंगात उपादाय उपादाय कर्णो कर्णो बाणानथापरान् बाणानथापरान् विव्याध विव्याध पांडवं हस्ते पांडवं हस्ते तस्य तस्य मुष्टिरशीर्यत मुष्टिरशीर्यत ततः पार्थो ततः पार्थो महाबाहुः महाबाहुः कर्णस्य कर्णस्य धनुरच्छिनत् धनुरच्छिनत् सशक्तिं सशक्तिं प्राहिणो तस्मै प्राहिणो तस्मै तां पार्थो तां पार्थो व्यधमच्छरैः व्यधमच्छरैः ततोनुपेतुः ततोनुपेतुः बहवो बहवो राधेयस्य राधेयस्य पदानुगाः पदानुगाः तांश्च तांश्च गांडीव निर्मुक्तैः गांडीव निर्मुक्तैः प्राहिणोत् प्राहिणोत् यमसाधनम् यमसाधनम् ततोऽस्याश्वान् ततोऽस्याश्वान् शरैस्तीक्ष्णैः शरैस्तीक्ष्णैः बीभत्सुः बीभत्सुः भारसाधनैः भारसाधनैः आकर्णमुक्तैः आकर्णमुक्तैः अवधीत् अवधीत् देहताः देहताः प्रापतन् भुवि प्रापतन् भुवि अथापरेण अथापरेण बाणेन बाणेन ज्वलितेन ज्वलितेन महौजसा महौजसा दिव्याध दिव्याध कर्णं कौन्तेयः कर्णं कौन्तेयः तीक्ष्णेनोरसि तीक्ष्णेनोरसि वीर्यवान् वीर्यवान् तस्य भित्वा तस्य भित्वा तनुत्राणां तनुत्राणां कायं कायं अभ्यगमच्छरः अभ्यगमच्छरः ततः ततः सतमसाविष्टो सतमसाविष्टो नस्व किञ्चित् नस्व किञ्चित् प्रजज्ञिवान् प्रजज्ञिवान् सगाढवेदनो सगाढवेदनो हित्वा हित्वा रणम् रणम् प्रायादुदङ्मुखः प्रायादुदङ्मुखः ततोऽर्जुन ततोऽर्जुन उदक्रोशत् उदक्रोशत् उत्तरश्च उत्तरश्च महारथः महारथः इति
श्रीमन्महाभारते श्रीमन्महाभारते विराटपर्वणि विराटपर्वणि षष्टितमोऽध्यायः षष्टितमोऽध्यायः अथ श्री अश्विनी देवता स्तोत्रम् प्रपूर्वगौ पूर्वजौ चित्रभानु गिरौ आशंसामि तपसा ह्यनन्तौ दिव्यौ सुपर्णौ विरजौ विमानौ अधिक्षिपन्तौ भुवनानि विश्वा किरण्मयौ शकुनी सांपरायौ नासत्यदस्रौ सुनसौ वैजयन्तौ शुक्लं वयन्तौ तरसा सुवेमौ अधिव्ययन्तौ असितं विवस्वतः ग्रस्तां सुपर्णस्य बलेन वर्तिकाम् अमुञ्चताम् अश्विनौ सौभगाय तावत् सुवृत्तौ अनमन्तमायया वसत्तमागाः अरुणा उदावहन् षष्टिश्च गावः त्रिशताश्च धेनवः एकं वत्सम् सुवतेतं दुहन्ति नानागोष्ठाः विहिता एकदोहनाः तावश्विनौ दुहतो घर्ममुख्यम् एकाम्नाभिम् सप्तशता अराश्रिताः प्रधिष्वन्या विंशतिरर्पिता अराः अनेमि चक्रम् परिवर्तते जरम् मायाश्विनौ समनक्तिचर्षणि एकं चक्रम् वर्तते द्वादशारम् षण्णाभिमेकाक्षम् ऋतस्य धारणम् यस्मिन् देवाः अधिविश्वे विशक्ताः तावश्विनौ मुञ्चतं मा विशीदतम् अश्विनौ इन्दुममृतम् वृत्तभूयौ तिरोधत्ताम् अश्विनौ दासपत्नी हित्वा गिरिम् अश्विनौ गामुदाचरन्तौ तदृष्टिमह्ना प्रस्थितौ बलस्य युवां दिशो जनयथो दशाग्रे समानं मूर्ध्नि रथयानं वियन्ति आसाम्यातम् ऋषयो नु प्रयान्ति एवा मनुष्याः क्षितिमाचरन्ति युवां वर्णान् विकुरुथो विश्वरूपान् ते धिक्षियन्ते भुवनानि विश्वा ते भानवोऽपि
अनुसृताश्चरन्ति अनुसृताश्चरन्ति देवा मनुष्याः देवा मनुष्याः क्षितिमाचरन्ति क्षितिमाचरन्ति तौरासत्यौ तौरासत्यौ अश्विनौ अश्विनौ वाममहेहम् वाममहेहम् स्रजञ्चयाम् स्रजञ्चयाम् विभुतः पुष्करस्य कौरासत्यौ अमृतौ वृतावृधौ ऋते देवाः तत्प्रपदेन सूते मुखेन गर्भम् लभेताम् युवानौ गतासुरेतत् प्रपदेन सूते सद्यो जातो मातरमत्तिगर्भः तावश्विनौ मुञ्चथो जीवसेगाः स्तोतुं न शक्नोमि गुणैर्भवन्तौ चक्षुर्विहीनः पथि सम्भ्रमोऽहः दुर्गेऽहमस्मिन् पतितोऽस्मि कूपे युवां शरण्यौ शरणं प्रपद्ये इति श्रीमन्महाभारते आदिपर्वणि श्री अश्विनी देवतास्तोत्रम् संपूर्णम् अथ नवग्रह प्रार्थना आदित्याय च सोमाय मंगलाय बुधाय च गुरु शुक्र शनिभ्यश्च राहवे केतवे नमः अथ क्षमा प्रार्थना यदक्षर पद भ्रष्टं मात्राहीनं च यद् भवेत् सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते अथ लोकक्षेम प्रार्थना स्वस्ति प्रजाभ्यः परिपालयन्तान्याज्येन मार्गेण महीं महिषाः ओ ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु अथ भगवत्समर्पणम् कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि अथ मङ्गलम् श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिना श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् Yeah.